ओम श्री गुरुभ्यो नमः हरि ओम नेत्रजहांगे स्वाहा नारायण स्वाहा नमः स्वाहा गोविंदाय नमः विष्णवे नमः सरस्वतनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरजनाय नमः वासुदेवाय नमः प्रज्वन्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अलोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तु मधुरजाचाः येदेवं बालकाः येते श्यामविराजनां ब्रह्मक्रमसमारभे त्वं भोहों वः कुञ्चवः ओं महाकुञ्जनः मन्दवः भोगं सत्यं मुण्डस्य उदरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् त्वमापो ज्योतिरसमृतं ब्रह्मभोर्गोऽसरं श्रीभगवताग्नेया भगवद्गीतान्तवे स्वपने द्वितीयमुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयकार्तेश्वरवराः कृते वैवस्वतमंदरे कलिगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरुदक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योः मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानस्ति शुभकृतनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे शुभऋतौ शुभवासरे शुभपक्षे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषनिष्ठायामस्य शुभतिथौ यजमानस्य गोत्रस्य नन्दस्य गौतमगोत्रस्य गोपालाचार्यनन्दस्य सत्यवतीनन्दस्य जयमणिनन्दस्य धर्मेणन्दरकुर्माणं गौतमगोत्रस्य मणिरामाचार्यनन्दस्य लक्ष्मीनरसिंहानन्दस्य सरकुर्माणं गौतमगोत्रस्य कृष्णमाचार्यनन्दस्य सूर्यमणिनन्दस्य ऐश्वर्यनन्दस्य हेमन्तनन्दस्य सरकुर्माणं सनातनगोत्रस्य अशोकचार्यनन्दस्य लक्ष्मीबाईनन्दस्य संतोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियनन्दस्य स्वातिनन्दस्य सहकुटुम्बानाम् उपनिरगोत्रस्य अशोक यादवनन्दस्य रूपालिनन्दस्य कौशिक यादवनन्दस्य सूरज यादवनन्दस्य सहकुटुम्बानाम् सुवर्णसगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशालीनन्दस्य सहकुटुम्बानां पालकगोत्रस्य वेंकटरमणानन्दस्य श्रीदेवीनन्दस्य साईमलक्ष्मीनन्दस्य साईमनोहरनन्दस्य सहकुटुम्बानां शिवसारगोत्रस्य नारायणनन्दस्य अन्नपूर्णानन्दस्य सुशांशैनन्दस्य कृष्णासायनं सहकुटुम्बानां पालपुरगोत्रस्य कृष्णारेड्डिनन्दस्य उमानन्दस्य साईप्रीतमरेड्डं सहकुटुम्बानां मिथुनगोत्रस्य शरचन्द्ररेड्डं चिकियानन्दस्य विकानन्दस्य भगवान् रेड्डिनन्दस्य शोभानन्दस्य सहकुटुम्बानां पुरुषानगोत्रस्य अश्वतनन्दस्य मनीषानन्दस्य नरसिंहारेड्डनन्दस्य हिमवतीनं सहकुटुम्बानां साङ्ख्यानन्दस्य श्रीशरणनन्दस्य विजयलक्ष्मणस्य श्रीकान्तनन्दस्य मनोजानन्दस्य वाल्मीकानन्दस्य श्रीनाथं जवञ्जनं सहस्रं कार्तिकं सहकुटुम्बानां कश्यपगोत्रस्य मुखे चैतन्यनन्दस्य स्वामीनन्दस्य विकासान्त अभिषेकं सहकुटुम्बानां चिरकुनाथगोत्रस्य मणिपालरेड्डनन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानं सहकुटुम्बानां सवलसेनगोत्रस्य मनोचार्यनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनं सहकुटुम्बानां दामोदरगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपोनस्य गोत्रस्य वंशीकृष्णानन्दस्य हेमदानं सहकुटुम्बानां वैद्युतिमहागोत्रस्य विजयकुमारनन्दस्य नागलक्ष्मीनन्दस्य कल्याणानन्दस्य विष्णुवर्धिका युवांशोदयानं सहकुटुम्बानां विविधगोत्रस्य विकासानन्दस्य पावनानन्दस्य लक्ष्मीसेनानन्दस्य वैभवानं सहकुटुम्बानां अक्षत्रगोत्रस्य भानुशङ्करनन्दस्य अनिकनन्दस्य रव्यानन्दस्य निशनन्दस्य सहकुटुम्बानां गुरुपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरानन्दस्य साहित्यानन्दस्य माधवनन्दस्य सहकुटुम्बानां विकलगोत्रस्य नागवेङ्कट सन्दीपनन्दस्य मौलिकानन्दस्य ज्ञाननन्दस्य वेंकटरामनन्दस्य श्यामरानन्दस्य सहकुटुम्बानां क्षणपगोत्रस्य नरेशनन्दस्य नागरानन्दस्य मनीश्वरं कार्तिकांस्य मल्लिकांस्य मणम्मानं सहकुटुम्बानां पैडिपालगोत्रस्य पावोरानन्दस्य शिवकुमारानन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकं दीप्तिमजनं प्रियान्नं रोहितानं सहकुटुम्बानां पद्मनेरगोत्रस्य सत्यनारायणस्य चन्द्रकलानन्दस्य नवीनकुमारां सुनीतानां सहस्रं दक्षिणानं सहकुटुम्बानां यादवकुलगोत्रस्य मोहनरेड्डिनन्दस्य वाणीनन्दस्य ऋषिकेशं सहकुटुम्बानां चिरकुनाथगोत्रस्य वेणुगोपालरेड्डिनन्दस्य उमादेवीनन्दस्य अश्वतीनन्दस्य मधुवर्धनन्दस्य सहकुटुम्बानां मधुकनैलगोत्रस्य शिवप्रसादानन्दस्य स्वातीनन्दस्य चौरतेजानं सुब्बारावनन्दस्य वेङ्कटरमणानं सहकुटुम्बानां भारद्वाजगोत्रस्य बलिरामनं चैशुनन्दस्य वेङ्कटश्रीकान्तनं सहकुटुम्बानां कौलिनिगोत्रस्य नरेन्द्रगौडनन्दस्य अनेतानन्दस्य श्रीधरगणतीश्वरस्य चरितानन्दस्य साहित्यगणं ऋतिकानन्दस्य विनयकुमारगौडं सवन्तिकानं सहकुटुम्बानां कौलिनिगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानाथ विजयसायगौडं राधिकानन्दस्य सहकुटुम्बानां कौलिनिगोत्रस्य नागभूषणं गौडनन्दस्य स्वरूपेणानन्दस्य साहित्यगौडनन्दस्य संगीतानं सहकुटुम्बानां जगदाभरणगोत्रस्य
वेङ्कटरमणमूर्तिनं शरणमन्दिस्य फल्गुणं सहब्रह्मणं रामानुजगोत्रस्य सन्दीप्नन्दिस्य श्रावणं श्रेयांजनं सहब्रह्मणं वासुदेवस्य नागराजनन्दिस्य श्रीरतनं च शिवकुमारं मानंजनं सहब्रह्मणं विदुरगोत्र चन्द्रमणं कल्पला देवीनन्दिस्य पृथ्वीनन्दिस्य तस्मन्निवेनं सहब्रह्मणं नागस्य गोत्रस्य शनिस्वरूपात्रानं प्रवारिणन्दिस्य अयान्नं सहब्रह्मणं विष्णुकुलगोत्रस्य ईश्वररावणं सत्यवदनं लोकेन नित्यस्य गुरुचरणन्दिस्य मिहिरानं किशोरं श्रीरतं निगितं निगितानं गान्धिनन्दिस्य नीतुनां च निजश्रेणां सहब्रह्मणं मात्रेस्य गोत्रस्य सूर्यनारायणमूर्तिनन्दिस्य गरुडशरणं सहब्रह्मणं गौण्यनिगोत्रस्य कनकराजुनन्दिस्य सीतानां च ऋत्विग्नं सायक्षेतानं सहब्रह्मणं मुप्पुनीलगोत्रस्य शिवशङ्करेणान्दिस्य ज्योत्स्नानन्दिस्य साई ईशितानं अभिरानं सहब्रह्मणं जिनकरगोत्रस्य पवनकुमारनन्दिस्य पद्मावती किरणमणं सहब्रह्मणं सहब्रह्मणं वसिष्ठमहागोत्रस्य किरणकुमारनन्दिस्य प्रियांकानन्दिस्य ईश्वरं जयरामनं सहब्रह्मणं दक्षिणमहामृगोत्रस्य शङ्करनन्दिस्य लक्ष्मीदेवीनन्दिस्य मनोहरनन्दिस्य भानुतेजनन्दिस्य मिहिरानं गौतमनं सहब्रह्मणं बलाद्गुरशिवगोत्रस्य साम्बशिवदीपनं शरजनं श्राव्यानं धृतीनं प्रभादेवीनं सहब्रह्मणं मार्कण्डगोत्रस्य अच्युतनं सुवर्णनं संहितनं जयितनं सहब्रह्मणं वसिष्ठमहाशिवगोत्रस्य साहित्यनिष्ठानस्य श्रावणीनं श्रीहनं सहब्रह्मणं मार्कण्डगोत्रस्य राममोहनं श्रीकरं सहिदीक्षणं प्रीतिनं सहब्रह्मणं सिंहगोत्रस्य संतोषकुमारहितानं वेङ्कटरमणं सहब्रह्मणं गौतमगोत्रस्य पट्टाभि रामाचरणं समाधनं सहब्रह्मणं भागवतगोत्रस्य रविचन्द्रनं च रामारणं सहब्रह्मणं मातृगोत्रस्य एयं मन्दिरं च लक्ष्मीदेवी लक्ष्मीविख्यानं सहब्रह्मणं इरुवरगोत्रस्य रवीन्द्रनाथरेड्डं च सुभाष निहारकरेड्डं कार्तिक रामचंद्र नागलक्ष्मण सहब्रह्मणं कश्यपरेश्वरस्य नवीन अंशनं सहब्रह्मणं कश्यपरेश्वरस्य प्रवीणकुमारनन्दिस्य उमानां च ऋत्विग्नामानसनं सहब्रह्मणं मुख्यं वेदगोत्रस्य सरोजिनी भायनान्दिस्य भाग्यानान्दिस्य श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रनां सहब्रह्मणं सोमराजगोत्रस्य इंदिराबाईनन्दिस्य मोहन शिवकुमार श्रीधरं विजयनं सहब्रह्मणं पुरीगोत्रस्य राजेन्द्रनन्दिस्य निर्मलानन्दिस्य नितीश्वरनन्दिस्य सहब्रह्मणं पुरसरगोत्रस्य अभिषेकं देविकानन्दिस्य आदित्यनं रियानं सहब्रह्मणं भारतगोत्रस्य उत्तशन्तमानस्य विनायकनं सहब्रह्मणं मार्कण्डेयगोत्रस्य श्रीकान्तं च महेश्वरनं अखिलं महाराष्ट्रं सहब्रह्मणं सूर्यगोत्रस्य विश्वनाथ प्रतापयादनन्दिस्य सदनानन्दिस्य श्रीयान् श्रीयादनं नितीक्षयादनं सहब्रह्मणं पश्चिमगोत्रस्य अशोककुमार शारदानं हरीशं विक्टोरियन बियानं स्निग्धानं सहब्रह्मणं पांडवगोत्रस्य बालकृष्णनन्दिस्य मंजुलानं नीरदानं जयसेनं मेयसेनं देवासनं सहब्रह्मणं बलगोत्रस्य सत्यवती देवनं श्रीकुमारं श्रीगौरनन्दिस्य निष्कानं सज्जनन्दिस्य पादसरदनं अमीशं श्रीरामनं सहब्रह्मणं सोदरगोत्रस्य दयानन्दनं च वरलक्ष्मीनन्दिस्य वाणीशनन्दनन्दिस्य नागराजनं सहब्रह्मणं पुलवालगोत्रस्य रोशनन्दिस्य इंदुनं अखिलं निष्ठानं सहब्रह्मणं कन्नकुलगोत्रस्य साईकिरणं च प्रतिभानं षण्मुखनन्दनं सहब्रह्मणं पूजलगोत्रस्य नरसिंहानन्दिस्य विजयलक्ष्मण चन्द्रशेखरं नदानं सहब्रह्मणं पूजलगोत्रस्य गीतश्रीनन्दिस्य राजनन्दविजयानं पुनर्रविणं सहब्रह्मणं भारतगोत्रस्य रतनभारद्वाजं संजयनं ऐश्वर्यं मधुकरं कार्तिकेयनं सहब्रह्मणं जमदगिरिगोत्रस्य शङ्कररामं शोभानं शिवकरं ललितं गायत्रीं महेशं धियानं सहब्रह्मणं कौण्डिन्यगोत्रस्य जयराम गौणन्दिस्य राणीनन्दिस्य अरुणकुमारं निकेतनं हर्षवर्धनं सहब्रह्मणं चन्द्रपालगोत्रस्य हरिप्रसादरेड्डन्दिस्य ज्योतिनन्दिस्य जितेन्द्रप्रसादरेड्डन्दिस्य दिलीप प्रसादरेड्डं सहब्रह्मणं परशुरामगोत्रस्य जयकुमारं देवीनं आराधनं आर्यनं सहब्रह्मणं कौण्डिन्यगोत्रस्य वासुगौनन्दिस्य काव्यानन्दिस्य प्रणवीनं जयश्रीनं सहब्रह्मणं आरुड्यगोत्रस्य हनुमन्तरावनन्दिस्य लक्ष्मीनन्दिस्य पार्थानन्दिस्य स्वातिनन्दिस्य रुक्मिणं आदित्यनं सहब्रह्मणं सनातनगोत्रस्य रघुचारिनन्दिस्य लावणीनं दीपकं पवनं शिवचरणं सहब्रह्मणं सनातनगोत्रस्य लोकश्रीनन्दिस्य रुन्नन्दिस्य बेङ्गलनं देयमानं सहब्रह्मणं पुरुगुनन्दगोत्रस्य कोटीश्वर रावणं शेषकुमारं वेङ्कटदेवं मतिकरं सहब्रह्मणं गार्गेयगोत्रसंज्ञानं अभिनन्दं भास्करं सहब्रह्मणं पालकयगोत्रस्य सोमय्यनन्दिस्य रूपदेवीनन्दिस्य शरण्यनन्दिस्य लितीशनिनीजनं सहब्रह्मणं मुदुरुपालगोत्रस्य सुधाकररेड्डं तरोजनन्दिस्य वंशीक्षमर्जितं धरादेवीनं मयूरकरं सहब्रह्मणं नङ्गूरुगोत्रस्य वरुण कुमारेण सुष्मन तन्मय मदन मोहन रेड्डं भूलक्ष्मी देवनं सहब्रह्मणं कौण्डिन्यगोत्रस्य धनचक्रं गौणन्दिस्य राजेश्वरनन्दिस्य हर्षवर्धन गौणन्दिस्य सहब्रह्मणं सनातनगोत्रस्य सिद्धार्थानन्दिस्य प्रियदर्शनन्दिस्य शोभा राणीनं सहब्रह्मणं मोदनगोत्रस्य रामभूपालेनं श्रावणन्दिस्य गोवर्धन विजयलक्ष्मण सहब्रह्मणं मार्कण्डेयगोत्रस्य वेणुगोपालनन्दिस्य वाणीश्वरं मेयितं प्रत्यक्षनं सहब्रह्मणं कुमनन्दगोत्रस्य अच्युतारेड्डिनन्दिस्य वर्धन राजेश्वरं नम्रतनं सहब्रह्मणं बेडबालगोत्रस्य रविशङ्करनन्दिस्य रजनीनन्दिस्य महेश्वरं विजयलक्ष्मण सहब्रह्मणं वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनन्दिस्य निर्मलं नरेन्द्रं सहब्रह्मणं भारतगोत्रस्य
మధునారాయణ నిఖిలానం సహబ్రహ్మణ కాశ్మీరస్య రమా దేవీనంత మనోదరాం సూర్యరావణం సహబ్రహ్మణ కౌండినివద్రస్య శ్రీహరిహర భాస్కర పన్నాం రాజశరమణాన్నిస్య మీనాక్షి దేవనం కేశవనం సహబ్రహ్మణం దంగుడభద్రస్య సంతోషడినాన్నిస్య విజయశ్రీనాన్నిస్య అంజనేయం ప్రచరితం సహబ్రహ్మణం కౌండిపుత్రస్య బాహుకోణన్నిస్య సాయుధం దీవనం గట్టితం సాయుధం సహబ్రహ్మణం మనోగడభద్రస్య వీర ప్రవీణం జయజన మహర్ష నిర్వాణం సహబ్రహ్మ శివభద్రస్య ఇంద్రకుమార శరణానం సూర్యకుమార గాఠీనం సహబ్రహ్మ నాగేంద్రమాణభద్రస్య అజిత్ కుమారాన్నిస్య మనీషం వేడుకన దీర్ఘం ద్రోణం గౌతమకుమారం సహబ్రహ్మణం గౌతమభద్రస్య మణికుమారం చౌడినంద వెంకటనాయకేశం సహబ్రహ్మ సూర్యకుమారభద్రస్య రాజేంద్రరామ్నిస్య సురేఖానాన్నిస్య శివరామకృష్ణ ప్రసన్నాన్నిస్య బాలాజీ ప్రసన్నం కళావదనం శృతినం సహకుటుంబానం ధనంజయపుత్రస్య వీర వెంకట సత్యనారాయణ వర్మణాన్నిస్య వాణినన్నిస్య సృజన్వర్మణాన్నిస్య లక్ష్మీ శృతిన మయానం ఋషినం సహకుటుంబానం వరిష్ఠవద్రస్య వెంకట సోమరాజం శివప్రియ మంత్రినం సహకుటుంబానం శ్రీవత్సర గోత్రస్య జగన్మోహన్ ధవళాన్నిస్య పవనం సైమాసనం భారతనం సహకుటుంబ రాజనపుత్రస్య శ్రీ కళ్యాణాన్నిస్య సుధా అనిలం శ్రీ వైష్ణవం సహకుటుంబానం రేణుగోత్రస్య అశ్వన్ రెడ్డినాన్నిస్య పావన టీజటన్ దేశంటన్ సహకుటుంబానం విజయభద్రస్య రాకేశం సహకుటుంబానం కోనారగోత్రస్య దుర్గావరం విపక్షి నిశ్చిత సైకుమార శైలి వైఖ్యం సహకం స్వర్ణసుభద్రస్య అగ్నిమిత్రాణాన్నిస్య శృతిన మహర్ష జ్ఞానేశ్వర రత్నమరణం సహబ్రహ్మణం సువర్ణసుభద్రస్య పరికిగోత్రస్య అరుణకుమారం బబీజానం గుణాధ్యానం గుణవర్ధనం సహబ్రహ్మణం పరికిగోత్రస్య అరుణకుమారాన్నిస్య సుదీక్షం సుమంత్రిగణం సుధరణం సహబ్రహ్మ జయకులవర్ధస్య మోహన్నిత్యాన్నిస్య సుచితానాన్నిస్య శ్రీ లవణిత శ్రీ రక్షణ రాజారణం సహబ్రహ్మణం కమండవత్రస్య రంగీగొండం సమంగమానం సైరంగం తులసిరం సహబ్రహ్మణం శ్రీశత్లగోత్రస్య వెంకట తులసిరం కర్తనం మధురమానస్య మహాలక్ష్మి సైద్రనాన్నిస్య శ్రీనివాసరం సత్యవతనం సహకమం కాపురం గోత్రస్య రాజేనాన్నిస్య ఇంజమానం కృష్ణానందిస్య గంగమనం శ్రీకరణం అన్యనం సహస్రం సహకమనం పసికామగోత్రస్య రాధాకృష్ణాన్నిస్య మదన దీపకం వైశాల వెంకటం జీవనం సహకమనం పసిరెడ్డి గోత్రస్య శ్రీకాంతాంతం మదన శ్రీయానందిస్య ముకుందం అనురాధనం సహకమనం మౌనినివద్రస్య శ్రీనివాసరాజనాన్నిస్య కృష్ణకుమారినాన్నిస్య ఋషికేశాన్నిస్య శ్రీలక్ష్మీనాన్నిస్య నగేనాన్నిస్య అదేజ్ఞానం సహబ్రహ్మణం రేచల్లగోత్రస్య చంద్రశేఖర రెడ్డినాన్నిస్య మాధురీనాన్నిస్య సాయికృష్ణారెడ్డినాన్నిస్య వజ్రమానం సహబ్రహ్మణం పార్వతీకరగోత్రస్య పుల్లలేనాన్నిస్య హేమలతనాన్నిస్య సిద్ధార్థ సాయితేజానాన్నిస్య భార్గవ్యాన్నిస్య చారువాణ్యాన్ని సూర్యతేజానం సహబ్రహ్మణం కౌన్యగోత్రస్య శ్రీధర్గోణాన్నిస్య రవితానం సచివదనం పరిణయం సహబ్రహ్మణం వెంకటగోత్రస్య గౌరవరెడ్డాన్నిస్య వాణిశ్రీనాన్నిస్య నాగ ఈశ్వర్ రెడ్డినం సహబ్రహ్మణం కౌన్య మునిగోత్రస్య నరసింహం సుమతి లక్ష్మవతిన గీతానం వేదానం ఆరోగ్యం సహబ్రహ్మణం పరిగోత్రస్య దొడ్డ వెంకట కేశవుడనాన్నిస్య వెంకటరత్న నగేశం సహబ్రహ్మణ తినాగోత్రస్య శ్రీనివాసనాన్నిస్య పూర్ణిమానాన్నిస్య రాహుల్నాన్నిస్య రమేశ్వరనం సహబ్రహ్మణం బలిశక్రగోత్రస్య వెంకట కేశవుడనాన్నిస్య లక్ష్మీనాన్నిస్య వెంకట సైచిత్యనాన్ని సహబ్రహ్మణం మరాకగోత్రస్య విజయకుమారాన్నిస్య నాగలక్ష్మణాన్నిస్య సంతోషిమారాన్నిస్య నూషనాన్నిస్య సామ్యాన్నిస్య శ్రేయానాన్నిస్య సాయికరం నరేశ్వరం సహబ్రహ్మణం గుండగోత్రస్య నాగరాజనాన్నిస్య కృష్ణమేన నేత్రం అఖిలం నవరామణం సహబ్రహ్మణం గీతాగోత్రస్య శ్రీనివాసరామన్నిస్య మీనాక్షరాన్నిస్య ఆదిత్యాన్నిస్య పార్థసారదేవం సహబ్రహ్మణం కౌండినివద్రస్య సునీలాన్నిస్య శ్రీకరణం గిరిజనం చంద్రనం సహబ్రహ్మణం పెద్దనేశ్వరస్య విజయగోపాల్ అశ్వకుమార్ శరత్చంద్రనాన్నిస్య నాస్యనాన్నిస్య సిద్ధాంత జయచంద్రనం సహబ్రహ్మణం శ్రీకృష్ణగోత్రస్య నాగభూషణాన్నిస్య లలితానాన్నిస్య వీరేంద్రనాన్నిస్య సుమర్షినాన్నిస్య ఆశ్రితాన్నిస్య గణేశాన్నిస్య ఆద్యామయాన్నం సహబ్రహ్మణం దేవగోత్రస్య కుమారనాన్నిస్య ప్రశాంతనాన్నిస్య ఎలివత్ కుమారాన్నిస్య వెంకటరమణాన్నిస్య అనంతమల సహబ్రహ్మణం గంగోత్రస్య యశోగంధాన్నిస్య పద్మావతనాన్నిస్య హరిప్రసాదనాన్నిస్య మంజులానంత గౌరవాన్నిస్య ముసుజన్ దేశనం సహబ్రహ్మణం హరిపార్వతస్య వారేంద్రరెడ్డినంత లింగారెడ్డి పద్మతినాన్నిస్య విజయభాషణం హరిప్రం నవీనం నవీనం సహబ్రహ్మం విశిష్టగోత్రస్య కిరణ్ కుమారాన్నిస్య ప్రియాంకానాన్నిస్య ఇత్తన జయరామణం సహబ్రహ్మణం కిరణ్ కుమారాన్నిస్య మాదన చంద్రయ్య లింగన్న పదనం సహబ్రహ్మం భార్గవవర్ధస్య లింగన్న నారాయణ మణిహంజన్ సహబ్రహ్మణం ధనేశ్వరవర్ధస్య వివేకానందాంశ లీలావతినాంశ వికాన్న భజన మనసన మంచిన సహబ్రహ్మణం వినోదగోత్రస్య మాదన చరణగోత్రస్య శేఖరాంశ శివారిజానం శిక్షణం సహబ్రహ్మణం కవిరమాశ్వరస్య రాజేశనం పుష్పం అభిషేకం సుప్రియానం సహబ్రహ్మణం మాతృగోత్రస్య వెంకట గోపాలకృష్ణ ముడిన నృత్యవారణాంశ వెంకట సూర్య అక్షరం విల్లాహరికం సహబ్రహ్మణం మార్కనగోత్రస్య శ్రీనివాస మంత్రి లక్ష్మీకానం సహబ్రహ్మణం మధ్యగోత్రస్య సాయినాథనాంశ మాదనం సహబ్రహ్మణం సహబ్రహ్మణం కళాంశగోత్రస్య ధర్మేంద్రనం శోభా నక్షత్రం రాధికానం సహబ్రహ్మణం పరిపాలగోత్రస్య వరసకృష్ణనాంశ వెంకటరమణాంశ దుర్గలక్ష్మణంత మణికరం నాగలక్ష్మణం సహబ్రహ్మణం బాలకృష్ణోత్రస్య వంశీకృష్ణంత లలితానం సహబ్రహ్మణం గణపతిగోత్రస్య పట్టాభి రామానందిస్య భారతసరస్వతినాంశ రవికుమారాంశ లక్ష్మీనాంశ
आदित्यरामण सहब्रह्मण देशदेवतस्य जलसेनान्यस्य जलचरान्यस्य वरुणकुमारान्यस्य तरुणान्यस्य वन्दनानं सहब्रह्मणं लक्ष्मीदेवतस्य सुब्रह्मण्यनान्यस्य पल्लवीनान्यस्य अन्येश्वरान्यस्य साईचरणं सहब्रह्मणं मीनाक्षरवर्धस्य श्रीनिवासान्यस्य विज्ञानान्यस्य वरुणतेजनं सहब्रह्मणं दिनेश्वरवर्धस्य अशोकान्यस्य देवलकान्यस्य राहुलान्यस्य राकेशान्यस्य श्रवणं निर्मलकुमार दिवाकर मणिकलं सहब्रह्मणं लक्ष्मीदेवतस्य रमेशकुमारान्यस्य शिवानन्दस्य कार्तिकनं सहब्रह्मणं त्रिनजरवर्धस्य कृष्णेनान्यस्य निर्मलानं शिवानन्दं सहब्रह्मणं मातृवर्धस्य आदित्यानन्दस्य निहारिकानं सहब्रह्मणं जयपालवर्धस्य श्रीधरेड्नन्दस्य प्रसन्नलक्ष्मणन्दस्य सन्तोषरेड्नन्दस्य जयश्रीडं सहब्रह्मणं सोलवर्धस्य महेन्द्र यादवनन्दस्य कुमारानं स्नेहानं साईशनं मनसं मल्लिकार्जुन वर्धनं सहब्रह्मणं कौशिकवर्धस्य नरकुमार संगीतकुमार निर्माणं दियांशनं सहब्रह्मणं श्रीवत्सवर्धस्य सूर्यकुमारानन्दस्य विजयानन्दस्य महाजन संजीवनं सहब्रह्मणं धनादेवर्धस्य पारायणानन्दस्य जनाभवनानन्दस्य आनन्दानन्दस्य कौशल्यानन्दस्य श्रीलक्ष्मणानन्दस्य नवमिका श्रीलक्ष्मणं सहब्रह्मणं वेदसवर्धस्य रामकृष्णानन्दस्य सीतालक्ष्मी श्रीलक्ष्मण मनपुराणं सहब्रह्मणं आर्य वारमुद्रस्य वेङ्कटस्वाम्यान्यस्य रत्नावतारान्यस्य नित्यश्रीनान्यस्य आदित्यानन्दस्य संयमानि लिङ्गपनं सहब्रह्मणं आनन्दश्वरस्य रतनान्यस्य राजेश्वरं सहब्रह्मणं लक्ष्मीन्द्रभद्रस्य श्रीगौरान्यस्य स्वप्नानन्दस्य लक्ष्मीकान्तान्यस्य हेमग्रान्यस्य लक्ष्मीनान्यस्य साईशारदानं सहब्रह्मणं प्रातःभद्रस्य बालयानन्द जनाभवनं आनन्द इंद्रेकलवर्धस्य वेंकटेशं श्रीदेवानन्दस्य अन्वितनं सहब्रह्मणं दयचलवर्धस्य राघवेश्वरानन्दस्य रमादेवीनान्यस्य रविकृष्णानन्दस्य जयदेवीनान्यस्य धन्यनागसाईश्वरं सहब्रह्मणं मुञ्चलवर्धस्य वेणुमाधवानन्दस्य मोहिनीन्द्र इतिसं एकसहस्रं सहब्रह्मणं मन्त्रिश्वरस्य श्रीनिवासानन्दस्य मञ्जुलानन्दस्य साई कृष्णमहिलानं सहब्रह्मणं कश्मीरश्वरस्य निखिलानन्दस्य अनवशरं सहब्रह्मणं बालभगवतस्य महेन्द्रेण गीतं निश्चितेन सहब्रह्मणं चन्द्रवर्धस्य रविनान्यस्य राधिकानन्दस्य अविनाशानन्दस्य वीरासं लक्ष्मणं सहब्रह्मणं शिववर्धस्य शंकर शैलदनं ओंकारलं शिवरणं सहब्रह्मणं मात्रैव निगलवर्धस्य वेङ्कटनारायणस्य इतिसावित्रीनान्यस्य यतिराज श्रीनिवासानन्दस्य मोहिनं सहब्रह्मणं पैलिपालवर्धस्य कोटावीर वेङ्कटसत्यनारायणस्य श्रीलक्ष्मणस्य सैदुर्गप्रसन्नस्य वेङ्कटतेजनं सहब्रह्मणं नागेश्वरवर्धस्य श्रीनिवासानन्दस्य स्वातिराणीनन्दस्य ऋषिकानं सहब्रह्मस्य पारंतिकाशान्त नागरिकानं योगाचरणं पाटलं भाग्यमनं सहब्रह्मणं अक्षरवर्धस्य ऋषिपदं निजमानं शंकुमानं साईमन्दं स्वातिनं सहब्रह्मणं कार्यवर्धस्य श्रीनिवासानन्दस्य वसन्तानन्दस्य अनितानन्दस्य नित्यञ्जनं सहब्रह्मणं गणापरिमतस्य साईनन्दस्य लक्ष्मीनन्दस्य हेमन्तप्रसन्नस्य नन्दिनं साईगरं संगीतं सहब्रह्मणं कौणिवर्धस्य पार्वतीनन्दस्य वेङ्कटेशानन्दस्य इन्द्रानन्दस्य लक्ष्मीप्रसन्नं सहब्रह्मणं वसुदेववर्धस्य स्वप्नानन्दस्य नागेन्द्रनन्दस्य नितिनं सहब्रह्मणं कौणिवर्धस्य वेङ्कटकृष्णभञ्जनन्दस्य अंजनेय कृष्णकुमारानन्दस्य विष्णुदेव कार्तिकनं सहब्रह्मणं कौणिवर्धस्य प्रदीपं पद्मावतीनन्दस्य वासन्तिनं बालमहेशं सहब्रह्मणं लिङ्गमहादेवस्य देवेन्द्रमणिधरं सहब्रह्मणं उपनिलवर्धस्य राजेन्द्रनन्दस्य निहितनन्दस्य ओंकारं सचिनं सहब्रह्मणं इंद्रवरवर्धस्य योगेशानन्दस्य वंशीधरानन्दस्य साईनाथानन्दस्य सहब्रह्मणं श्री भगवदाग्नेय भागवतरेजन्नासन्ध्य साईन्याद्रि देवी कोटमदेवता पूजननिवर्षवं ध्यानत्रमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमस्ते श्रीमातृनमः ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं मक्षतां समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः समर्पयामि यज्ञोपवीतार्थं मलङ्करणार्थं पुष्पं समर्पयामि भूमार्पणं नानाविधपरिमलपत्रपूजां करिष्ये ॐ ॐ ॐ प्रकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः सुरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः जये नमः स्वाहाय नमः प्रधाय नमः सुधाय नमः संज्ञाय नमः हिरण्मयाय नमः लक्ष्म्यै नमः नित्यपुष्टाय नमः देवावर्त्यै नमः आदित्याय नमः विद्याय नमः नित्याय नमः वसुधाय नमः वसुधारण्याय नमः अमराय नमः कान्ताय नमः कामाक्ष्यै नमः गौरसंभवाय नमः अनुकर्णाय नमः उदये नमः नमगाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः नित्याय नमः लोकशोकविनाशिने नमः धर्मणाय नमः रमणाय नमः लोकमात्रे नमः रत्नप्रियाय नमः रत्नहस्ताय नमः पद्माक्षय नमः पद्मसुन्दर्याय नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्यै नमः पद्मिन्यै नमः पद्मकन्दिन्यै नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादाभिमुख्ये नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदचिरभय इंद्राय नमः इंद्रसिद्धाय नमः महाराज नमः भूषे नमः शिवाय नमः शिवकर्त्यै नमः सत्याय नमः विमलाय नमः
సహోదరి నమ ఇంద్రపూజాయ నమ ఇందిరాయ నమ ఇందు సీతరాయ నమ ఆహ్లాయ జనన్య నమ గోష్ఠీయ నమ శివాయ నమ శివగత్య నమ సత్య నమ విమలాయ నమ విశ్వజనన్య నమ న్యాయజనాశన్య నమ తెలుగుశరణ్య నమ శాంతాయ నమ శివాయ నమ శ్రీయ నమ భాస్కర్య నమ वीरवण्याय नमः परारोहाय नमः अस्मिन्याय नमः वसुन्धराय नमः प्राणाङ्गाय नमः अरण्ये नमः रामान्ये नमः राजान्याप्ये नमः जय नमः श्रीनदम्याय नमः उपवेशनदानन्दाय नमः वरलक्ष्म्ये नमः वसुप्रदाय नमः धन्यप्राकाराय नमः मधुधन्याय नमः जय नमः मंगलादेव्यै नमः विष्णुवाक्यसरसिदाय नमः नारायणमर्दिदाय नमः नारदरञ्जनाय नमः सर्वभद्रवाहिन्ये नमः दुर्गाय नमः महाकाल्यै नमः ब्रह्मविष्णुदेवाय नमः विकाराज्ञानसम्पन्नाय नमः उपनेश्वर्यै नमः देवार्चय नमः नानाविध परिमलभद्र पुष्प पूजां समर्पयामि सोपं वनस्पतिर्वं वेदिव्यै नानागन्धस्वरं नाग्नेय सर्वदेवानां सोपोऽयं प्रतियतं स्वप्नाग्रापयामि नैवेद्यं मोघोर्भवस्व तत्सवितृवरेण्यं भर्गो देवस्य धीमहि परिषिञ्चमृतमस्तमृत वस्त्रनमसि ऊर्ध्वस्कम्बरकं सोमार्जनं पादप्रख्यादयामि पुनः आसनेन ताम्बूलार्थं मक्षिदानमर्पयामि कर्पूरनीराजनम् ओम समर्पयामि मंत्रपुष्पं राजाय प्रसे दाहिने नमः वयं वै स्नानाय क्रमे समें कामाय वशं कामेश्वरो वै श्रवणोददातो कुबेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्म ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्पुरुषं तत्सरति भूतेषु गुहाय विष्णुमुद्देशं यज्ञास्त्रं वशंकारस्त्रं इंद्रस्त्रं रुद्रस्त्रं विष्णुस्त्रं ब्रह्मास्त्रं प्रजापतितापः मूर्तिदेवसमृतं ब्रह्मावोर्वोऽसुरविधनसर्वविद्यानां ईश्वरसर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमे अस्तु सदा शिवं वेदोक्तसुवर्णदिव्य मन्त्रपुष्पं नमस्कार पूजां समर्पयामि।